अर्चत प्रार्चत प्रियमेधासोऽर्चत अर्चन्तु पुत्रका उत पुरन्नधृष्वर्चत अर्चत प्रार्चत ॐ यो वेदां ब्रह्मणो वेदामृतेनामृतां पुरीं तस्मै ब्रह्म च ब्रह्म आयुः कीर्तिं प्रजां ददुः श्रीगुरुभ्यो नमः हरिः ॐ शम्भवे नमो नमः शम्भवे च शम्भवे नमः शम्भवे च शम्भवे च शम्भवे शम्भवे च मयो भवे च शम्भवे शम्भवे च मयो भवे शम्भव इति शम्भवे च मयो भवे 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 च नमो नमश्च मयो भवे च नमः मयो भव इति मयः भवे च नमो नमश्च नमः शङ्कराय शङ्कराय नमश्च नमः शङ्कराय नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय च शङ्कराय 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 च मयस्कराय मयस्कराय शङ्कराय शङ्कराय च मयस्कराय शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय मयस्कराय च नमो नमश्च मयस्कराय मयस्कराय च नमः मयस्करायेति मयः कराय च नमो नमश्च नमः शिवाय शिवाय नमश्च नमः शिवाय नमः शिवाय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय शिवाय च शिवतराय शिवतराय च शिवाय च शिवतराय च शिवतराय शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमश्च शिवतराय शिवतराय च नमः शिवतरायेति शिवतराय शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति ॐ सन्तुना संविदो भवन्तो महान्तो न गृह्णन्तो तथास्तु वंशोद्भवस्य रेवन्त रेड्डी नामधेयस्य जन्मदिनोत्सवाख्ये कर्मणि दीर्घायुष्याभिवृद्धिरस्तु तथास्तु संपूर्ण आयुरारोग्य ऐश्वर्याभिवृद्धिरस्तु तथास्तु यजमानस्य कृत तेलंगाना राष्ट्र राज्य सकल सस्याभि भोगभाग्याभि अष्टैश्वर्याभिवृद्धिरस्तु तथास्तु लोकाः समस्ताः सुखिनो भवन्तु समस्त सन्मङ्गलानि भवन्तु सत्याः सन्तु यजमानस्य कामाः కోటిలింగేశ్వరుడు అనంత కోటి ఫలితాలనిచ్చి ఆ పరమేశ్వర అనుగ్రహంతో సమస్తమైన శుభములు కలగాలని వేదాశీర్వచనాన్ని తెలుపుతున్నాం. జయ హో కోటి దీపోత్సవానికి జయ జయ హో జయ హో కోటి దీపోత్సవానికి జయ జయ హో.